मध्यसुधाग्निमणिमण्डपरत्नवैद्या सिंहासनां परिगतां परिपीतवर्णां पीताम्बराभरणमाल्यविभूषिताङ्गीं देवीं भजामि धृतमोग्रवेरिजिह्वां जिह्वाग्रमादाय करेण देवीं वामेन शत्रुं परिपीडयन्तीं गदाविघातेन च दक्षिणेन पीताम्बराढ्यां त्रिभुजां नमामि मध्ये सुधाग्निमणिमण्डपरत्नवैद्यां सिंहासनां परिगतां परिपीतवर्णां पीताम्बराभरणमाल्यविभूषिताङ्गीं देवीं भजामि धृतमोग्रवेरिजिह्वां जिह्वाग्रमादाय करेण देवीं वामेन शत्रुं परिपीडयन्तीं गदाविघातेन च दक्षिणेन पीताम्बराढ्यां त्रिभुजां नमामि मध्ये सुधाग्निमणिमण्डपरत्नवैद्यां सिंहासनां परिगतां परिपीतवर्णां पीताम्बराभरणमाल्यविभूषिताङ्गीं देवीं भजामि धृतमोग्रवेरिजिह्वां जिह्वाग्रमादाय करेण देवीं वामेन शत्रुं परिपीडयन्तीं गदाविघातेन च दक्षिणेन पीताम्बराढ्यां त्रिभुजां नमामि मध्ये सुधाग्निमणिमण्डपरत्नवैद्यां सिंहासनां परिगतां परिपीतवर्णां पीताम्बराभरणमाल्यविभूषिताङ्गीं देवीं भजामि धृतमोग्रवेरिजिह्वां जिह्वाग्रमादाय करेण देवीं वामेन शत्रुं परिपीडयन्तीं गदाविघातेन च दक्षिणेन पीताम्बराढ्यां त्रिभुजां नमामि मध्ये सुधाग्निमणिमण्डपरत्नवैद्यां सिंहासनां परिगतां परिपीतवर्णां पीताम्बराभरणमाल्यविभूषिताङ्गीं देवीं भजामि धृतमोग्रवेरिजिह्वां जिह्वाग्रमादाय करेण देवीं वामेन शत्रुं परिपीडयन्तीं गदाविघातेन